हरिकृष्ण श्रीमद्भगवद्गीता चेप्टर् नम्बर् 11, वास् नम्बर् 9. सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमम् रूपमैश्वरं सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् जय उवाच एवो तथो राजन महायोगेश्वरो हरि दर्शयामास पार्थाय पार्थय परमेर अर्थात संजय ने कहा हे राजा इस प्रकार कहकर महायोगेश्वर भगवान ने अर्जुन को अपना विश्वरूप दिखलाया